हृतं नष्टञ्च लभ्यते। ग्रीष्मविरामकाले सख्याः आमन्त्रणं प्राप्तवत्या मया तद्गृहं गतं। पुत्र्याः रङ्गमञ्चप्रवेशकार्यक्रमाय तत्र आगताः बहवः आसन्। मातामही, मातामहः, पितृव्यपरिवारः, मातृव्यपरिवारजनाः, सर्वेषां बाल्यकालवयस्याः, विविधविद्यानाम् आरम्भशिक्षकाः इति बहूनाम् उपस्थित्या उत्सवाकृतिम् अधरत् तद्गृहम्। एवं सति गृहवासिसमूहे वस्तूनाम् अयथास्थानप्राप्तिः अनिवार्या इति भवत्सु बहुभिः ऊहः कृतः स्यात्। तत्तु साधु एव। लुप्तवस्तूनां पुनरन्वेषणसंस्कारः द्वित्रवारं सोत्साहं बहुभागिभिः प्रावर्तत। ततः परं कस्यचित् मुख्यवस्तोः अन्वेषणसमये मञ्जुला नाम काचित् गृहवासिनी सर्वेषाम् आदरपात्रं झटिति अवहत्। तत्र मन्त्रजालं वा चाटुकौशलं वा अन्यत् किमपि वा हेतुः किं? भवतां मनसि यत् प्रतिभाति तत् साधु स्वीक्रियताम्। सा मञ्जुला अस्खलितमनाः मन्दस्वरेण सोत्साहं किञ्चित् रहस्यम् अकथयत्। अहम् एकं श्लोकं वदामि, तत् भवन्तः वावद्यमानाः कथमपि नष्टं वस्तु पुनः प्राप्स्यन्ति इति सूचयित्वा सर्वान् तं श्लोकम् अश्रावयत्। कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण हृतं नष्टञ्च लभ्यते। अविश्वासिनः, ईषद्विश्वासिनः, सम्पूर्णविश्वासिनः च इति त्रिधा विभक्ताः वयम् अन्वेषणे मग्नाः जाताः। किञ्चित्कालानन्तरम् अस्मासु बहवः इतरेषु कार्येषु अपि मग्नाः जाताः। अकस्मात् प्राप्तं, लब्धं, तत् नष्टं वस्तु प्राप्तम् इति सख्याः घोषणा सम्पूर्णं गृहम् एव अपूरयत्। सर्वे विस्मयेन, अविश्वासेन, ईप्सया च तत् श्लोकं परिशीलितवन्तः। सः श्लोकः शीघ्रमेव लिखितरूपं प्राप्य देवतायतनकवाटे अवलिप्तः अभवत्। बहुवारं सः श्लोकः प्रयुक्तः, बहुवारञ्च लुप्तानि वस्तूनि प्राप्तानि। कार्तवीर्यार्जुनः सहस्रेण बाहुभिः अव्यक्तः सन् अन्वेषणम् अकरोत् किम्? अथवा तद्बृहत्तरं कार्यम् अकरोत् किं यत् जनानां मनसि स्मरणसमुद्रे सहस्रबाहुभिः इत्युक्ते 500 अङ्गुलीभिः आलोडनं कुर्वन् यथार्थं स्मरणं चित्वा तेषां पुरतः स्थापयति, येन जनाः लुप्तवस्तु पुनः प्राप्तम् इति चिन्तनेन कार्तज्ञतां प्रकटयन्ति। अथवा ततोपि अन्यत् किमपि स्यात् वा? एतस्य लेखस्य उट्टङ्कनावसरे मम गृहे अनुजा उपनेत्रस्य अन्वेषणम् आरब्धवती। समये स्मृत्वा वयं कार्तवीर्यार्जुनस्य आश्रयं स्वीकृतवन्तः। वयं 4 जनाः अन्वेषणे मग्नाः। अवकरवस्तुभिः सह क्षिप्तं वा इति चिन्तयन्ती मम अनुजा तत्पतिध्वनिना प्रमुदिता अभवत्। प्राप्तं, प्राप्तम् इति।